वीर्यं मयि देहि ॐ बलमसि बलं मयि देहि ॐ ओजोस्योजो मयि देहि ॐ मन्युरसि मन्युं मयि देहि ॐ सहोऽसि सहो मयि देहि ॐ तनोवाग्नेऽसि तन्वं मे पाहि ॐ आयुर्दाग्नेऽसि आयुर्मे देहि ॐ वक्षोदाग्नेऽसि वक्षो मे देहि ॐ अग्नेयन्मे तन्वा भूनं तन्म आकृण सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी लोकोऽयं शोभरहितः सज्जनाः सन्तु निर्भयाः अस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण मही महिषाः ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु ॐ शान्तिः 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 కూర్చోండి ఈ హోమము ఎంతో పవిత్రము ఈ కర్మయ లోకంలో శ్రేష్టం కదా ఈ కర్మయ లోకంలో శ్రేష్టం కదా ఈ హోమము ఎంతో పవిత్రము ఈ కర్మయ లోకంలో శ్రేష్టం కదా